समर्पयामि। देवराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो ज्योतिप्रचोदयात्। दीपाराधनमुहूर्तः शुभमुहूर्तोऽस्तु। धूपमाग्रापयामि। महागणाधिपतये नमः। सुपरिमलधूपमाग्रापयामि। महागणाधिपतये नमः। साक्षात् स्थापित प्रत्यक्षता दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। नैवेद्यं निवेदयामि। ॐ भूर्भुवस्सुवः प्रोक्ष्यामि। प्राणाय स्वाहा पानाय स्वाहा यानाय स्वाहा समानाय स्वाहा ब्रह्मणे नमः। मध्ये मध्ये उदकपानीं समर्पयामि। भोजनमुत्तराभोजनं समर्पयामः। हस्तो प्रक्षालयामः पादौ प्रक्षालयामः। ब्रह्मे गोपाय मङ्गलो विघ्नराजाय महनीयगुणात्मने कानिपाकनिवासाय विनायकाय मङ्गलम्। नीराजनदीपन्तरस्यामि। शुद्धाचमनीयं समर्पयामि। भक्तानां नमस्करोमि। मंगलाय बुधाय च कर्षणेभ्यश्चाराहवे केतवे नमः। श्रीमन्तवे आदित्याय नवग्रह देवतामावाहयामि। देवताभ्यो नमः। इन्द्राग्नियमरणितवर्णबाजुकुभैरीशान्यादष्टदिक्पालकदेवतामावाहयामि। स्थापयामि पूजयामि। प्राणानि वैधास्तारभक्पयते यावत् पूजावधारकं तावत् प्रीतिभावेन कल्पे पादो दक्षिणे ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गम् जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कनकमहामणिभूषितलिङ्गं मणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयत्नविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवगणार्चितसेवितलिङ्गं भावये भक्तिभिरेव च लिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गम् परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। लिङ्गाष्टकमिदं पुण्यं यत्पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनाथं सदानन्दभाजम्
भवद्भव्यभूतेश्वरं भूतनाथं शिवं शङ्करं शम्भुमीशानमीडे गणेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशाधिपालम् जटाजूटगङ्गोत्तरं कैर्विशिष्यं शिवं शङ्करं शम्भुमीशानमीडे मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरन्तम् अनादिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमीशानमीडे वटाधो निवासं महाट्टाट्टहासं महापापनाशं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमीडे गिरीन्द्रात्मजा सङ्गृहीतार्थदेहं गिरौ संस्थितं सर्वदा पन्नगेहम् परब्रह्म ब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यां दधानं पदाम्भोजनं राय कामं दधानम् बलिवर्धयानं सुराणां प्रधानं शिवं शङ्करं शम्भुमीशानमीडे शरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम् अपर्णाकटत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमीशानमीडे हरं सर्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनुजं दहन्तं शिवं शङ्करं शम्भुमीशानमीडे स्वयं यः प्रभाते नखशूलपाणे पठे स्तोत्ररत्नं गृह प्राप्य रत्नौ सुपुत्रं सुधान्यं सुमित्रं कलत्रं विचित्रैः समाराध्य मोक्षं प्रयाति यज्ञस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां रुद्रो मामिषान्तः स्वाहा रुद्राय शम्भवे मृत्युर्मे शिव शिव शंकर हर हर शंकर जय जय शंकर दिगिरारा प्रियतांडव शंकर प्रकट शुभंकर प्रणय भयंकर दिगिरारा शिव शिव शंकर हर हर शंकर जय जय शंकर दिगिरारा प्रियतांडव
లింగమై ఆవహించరా ఢమఢమఢమని డమరుక ధ్వని సలిపి చడదని వదిలించరా శ్రీవాయులింగమై సంచరించరా అణువణువున తన తనువున నిలిచి చలనమే కలిగించరా భస్మం చేసే అసురునే అగ్నిలింగమై ప్రవికా